गणपतिं भवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनस्सन्वन्नोतिभिस्ते रसादनं प्रणो देवी सरस्वती वाजेर्वाजिनीवती धेनामनुत्यवतु श्री गणेशाय नमः श्री सरस्वत्यै नमः श्री गुरुभ्यो नमः हरिः ओम् ओम गुरुब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः श्री गुरुभ्यो नमः हरिः ओम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेभ्यं स्मरामि लाभस्येषां जयस्येषां कुतस्येषां पराभवः येषां लाभस्येषां जयस्येषां कुतस्येषां पराभवः येषां इन्द्रियवरस्यामो हृदयस्थो जनार्दन आपदां महत्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते ओम श्री लक्ष्मी नारायणाभ्य नमः उमा महेश्वराभ्य नमः वाणी हिरण्यगर्भाभ्य नमः श्रीजी पुरंदराभ्य नमः अरुंधति वशिष्ठाभ्य नमः श्री सीतारामचंद्र स्वामी देवताभ्यो नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो सर्वभूतेभ्यो नमो नमः ब्राह्मणेभ्यो सर्वभूतेभ्यो नमो नमः ब्राह्मणेभ्यो सत्वरेभ्यो नमो नमः ओम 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 उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारका एते भूमिभारक एतेषां क्रोधेन ब्रह्म कर्म समारभे ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ओम विष्णवे नमः ओम सूर्याय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रत्युम्नाय नमः निरुक्ताय नमः पुरुषोत्तमाय नमः लोक्ष्याय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः ओम हरये नमः ओम श्री कृष्णाय नमः ओम श्री कृष्ण परब्रह्मणे नमो नमः ओम नमो भक्त्या समस्तक्षेत्रद्वारा श्री परमेश्वरामुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने अभ्युदय मुहूर्ते श्वेतवराह कल्पे वैवस्वता मन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योः मध्यप्रदेशे समस्तदेवता ब्राह्मण हरिहर श्री मुक्तेश्वर सहित श्री सीतारामचंद्र स्वामी देवता सन्निधौ अस्मिन् वर्तमान व्यवहारिक चन्द्रमानेन श्री विश्ववसुनाम संवत्सरे कार्तिक मासे वासरस्तु दक्षिणायने वासरस्तु शुभवासरयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुरुविशेषण विशिष्टायां शुभदिनौ श्रीमान् श्रीमतः गोत्रो भवस्य गौर्णन्यसु गोत्रो भवस्य ओर्घन्ति वेङ्कटरमण नामधेयस्य धर्मवत्ते समेतस्य शिरीषा नामधेयस्य अस्य यजमानस्य
कुमारस्य गुहान् नामधेयस्य कुमार्तस्य गुह्य ईशानी नामधेयस्य अस्य यजमानस्य कौण्डिन्यसगोत्रभवस्य घोरगण्डे सुब्रह्मण्यं नामधेयस्य मणिकुमार नामधेयस्य अस्य यजमानस्य गोत्रभवस्य सूर्यकुलगोत्रभवस्य वरप्रसाद नामधेयस्य धर्मवत्ते समेतस्य भवानी नामधेयस्य साई दिलीप नामधेयस्य अस्य यजमानस्य कौण्डिन्यसगोत्रभवस्य लक्ष्मी नरसिंहमूर्ति शर्मा नामधेयः अस्य यजमानस्य वैरिपालगोत्रोद्भवस्य जट्टिबाजी बाबु नामधेयस्य धर्मवत्ते समेतस्य राजेश्वरी नामधेयस्य चिन्मयी नामधेयस्य कुमारदास्य चिन्मयी नामधेयस्य मालिनी नामधेयस्य वैरिपालगोत्रोद्भवस्य रामबाबु नामधेयस्य धर्मवत्ते समेतस्य सुजाता नामधेयस्य अस्य यजमानस्य कुमारस्य नाग साई नितिन नामधेयस्य ज्ञानेश्वर नामधेयस्य अस्य यजमानस्य चन्द्रकेशव गोत्रोद्भवस्य वेंकटरमण नामधेयस्य धर्मवत्ते समेतस्य नागलक्ष्मी नामधेयस्य कुमारस्य विजय भास्कर नामधेयस्य कुमार्तस्य वर्षिका अनन्या नामधेयस्य अस्य यजमानस्य वैरपालगोत्रोद्भवस्य शिवकुमार नामधेयस्य श्रीदेवी नामधेयस्य कुमारस्य मुरळीकृष्ण नामधेयस्य कौशिल नामधेयस्य दुर्गाम्बा नामधेयस्य अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य महेश कुमार शर्मा नामधेयः मम धर्मवत्ते समेतस्य उत्कल नामधेयस्य मम ज्येष्ठकुमारस्य वेंकटशिवकृष्णकुमार नामधेयस्य विजय कुमारस्य लक्ष्मीकांत शर्मा नामधेयः मम लक्ष्मी नरसिंहमूर्ति नामधेयः अस्य यजमानस्य सह कुटुम्बानां क्षेमस्थैर्य धैर्य विजय अस्य यजमानस्य पुलिगोलगोत्रोद्भवस्य साम्बरेड्डी नामधेयस्य शिवरामकृष्णरेड्डी नामधेयस्य निखिलेश रेड्डी नामधेयस्य हिमजा नामधेयस्य अस्य यजमानस्य सह कुटुम्बस्य क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्यैश्वर्यावृत्यर्थम् अस्य यजमानस्य नाभिल्ल गोत्रोद्भवस्य मोहन सुवेद्र गुप्ता नामधेयस्य धर्मवत्ते समेतस्य भुवनेश्वरी नामधेयस्य अस्य यजमानस्य गोत्रोद्भवस्य श्रीवत्स गोत्रोद्भवस्य रामराजु राम ब्रह्मानंदराव नामधेयस्य धर्मवत्ते समेतस्य कनकदुर्गा नामधेयस्य अस्य यजमानस्य जनकुल गोत्रोद्भवस्य मुल्लपूडी शिवलिंग प्रसाद नामधेयस्य धर्मवत्ते समेतस्य विजय निर्मला नामधेयस्य अस्य यजमानस्य एलिचल्ल गोत्रोद्भवस्य अडपा श्रीनिवास श्याम किशोर नामधेयस्य धर्मवत्ते समेतस्य लता नामधेयस्य अस्य यजमानस्य काश्यपस गोत्रोद्भवस्य कामराजु सुनील कुमार नामधेयस्य वेंकट धर्मवत्ते समेतस्य वेंकट ललिता नामधेयस्य अस्य यजमानस्य नाबेल्ल गोत्रोद्भवस्य कालम शेट्टी सुरेंद्र गुप्ता नामधेयस्य धर्मवत्ते समेतस्य भुवनेश्वरी नामधेयस्य अस्य यजमानस्य जनकनील गोत्रोद्भवस्य दुर्गा श्रीनिवास कुमार नामधेयस्य धर्मवत्ते समेतस्य पद्मावती नामधेयस्य अस्य यजमानस्य नोजल्ल गोत्रोद्भवस्य रामकृष्ण नामधेयस्य अस्य यजमानस्य कंदल गोत्रोद्भवस्य शिव मुत्याल शिवशंकर नामधेयस्य धर्मवत्ते समेतस्य रोजा रमणी नामधेयस्य अस्य यजमानस्य जनकुल गोत्रोद्भवस्य मुल्लपूडी शिवलिंग प्रसाद नामधेयस्य धर्मवत्ते समेतस्य विजय निर्मला नामधेयस्य अस्य यजमानस्य कौण्डिन्य गोत्रोद्भवस्य श्रीराम चंद्रशेखर नामधेयस्य धर्मवत्ते समेतस्य नागज्योति नामधेयस्य अस्य यजमानस्य वैरपाल गोत्रोद्भवस्य मग्गम सागर नामधेयस्य धर्मवत्ते समेतस्य श्रीदिव्या नामधेयस्य अस्य यजमानस्य जनकुल गोत्रोद्भवस्य तोटकोर दिनेश नामधेयस्य धर्मवत्ते समेतस्य संगीता नामधेयस्य अस्य यजमानस्य जनकुल गोत्रोद्भवस्य क्रांतिकुमार नामधेयस्य धर्मवत्ते समेतस्य श्रीदुर्गा नामधेयस्य अस्य यजमानस्य जनकुल गोत्रोद्भवस्य लोकेश नामधेयस्य धर्मवत्ते समेतस्य हारिका नामधेयस्य अस्य यजमानस्य काश्यपस्य गोत्रोद्भवस्य वेंकट शिवरामकृष्ण नामधेयस्य धर्मवत्ते समेतस्य वाणी बाल नामधेयस्य अस्य यजमानस्य मिसिमिल्ल गोत्रोद्भवस्य श्रीनिवास चंदो श्रीनिवास नामधेयस्य अस्य यजमानस्य कुमारस्य श्रीवत्सव नामधेयस्य कुमार्तस्य गायत्री नामधेयस्य विजयलक्ष्मी नामधेयस्य अस्य यजमानस्य
सुङ्कचनाशगोत्रोपवस्य जीवी कृष्णरामनामधेयस्य धर्मवती समेत सिन्धुरादेवीनामधेयस्य यजमानस्य कुमारस्य आदित्य गणेश नामधेयस्य यजमानस्य कोनकञ्चिगोत्रोपवस्य नदीपल्ले भूपेन्द्र सिंहनामधेयस्य श्रीलक्ष्मी नामधेयस्य राघवेन्द्र नामधेयस्य अभिराम नामधेयस्य राघवेन्द्र साकेत राम नामधेयस्य यजमानस्य गोत्रोपवस्य पैडबाल गोत्रोपवस्य गंधम रविचंद्र नामधेयस्य धर्मवती समेतस्य अनुपमा नामधेयस्य यजमानस्य पशुपतिल गोत्रोपवस्य तुमारं नरेंद्र कुमार नामधेयस्य रमा नामधेयस्य यजमान धर्मवती समेतस्य रमा नामधेयस्य यजमानस्य गोत्रोपवस्य श्रीवत्स गोत्रोपवस्य रामराजु राम ब्रह्मानंदराव नामधेयस्य धर्मवती समेतस्य कनकदुःखा नामधेयस्य यजमानस्य एडेल गोत्रोपवस्य चला वेंकट श्रीराम नामधेयस्य धर्मवती समेतस्य त्रिवेदी नामधेयस्य यजमानस्य गोत्रोपवस्य जनकुल गोत्रोपवस्य तोटूर नागेश कुमार नामधेयस्य धर्मवती समेतस्य विजयलक्ष्मी नामधेयस्य यजमानस्य विप्पल गोत्रोपवस्य कल्याण साई पवन नामधेयस्य धर्मवती समेतस्य तोता यामिनी प्रियंका नामधेयस्य यजमानस्य उल्लट्ल गोत्रोपवस्य नादिशक्ति श्रीहर्ष नामधेयस्य धर्मवती समेतस्य हरिणी नामधेयस्य यजमानस्य परिपाल गोत्रोपवस्य कल्याण वेंकटकृष्ण नामधेयस्य विजयराजेश्वरी नामधेयस्य यजमानस्य परिपाल गोत्रोपवस्य कल्याण सतीश कुमार नामधेयस्य यजमानस्य परिपाल गोत्रोपवस्य वेंकट शेषकुमारी नामधेयस्य यजमानस्य उत्ताल गोत्रोपवस्य मंटपल्ली सत्यसाई नामधेयस्य सत्यसाई सांभमूर्ति नामधेयस्य यजमानस्य मुनगशाल गोत्रोपवस्य कोट्टूरि सुनील कुमार नामधेयस्य यजमानस्य गोत्रोपवस्य नाभेल गोत्रोपवस्य गुडिवाड जयकुमार नामधेयस्य यजमानस्य गोत्रोपवस्य परिपाल गोत्रोपवस्य चिरुमाविल रामबाबु नामधेयस्य यजमानस्य गोत्रोपवस्य ग्रंथिशिल गोत्रोपवस्य काकत्तवर्ती अमर कुमार नामधेयस्य यजमानस्य गोत्रोपवस्य इनकल कोपाऊरि गिरिधर नामधेयस्य यजमानस्य गोत्रोपवस्य सोनकुल गोत्रोपवस्य दासु लक्ष्मीनारायण नामधेयस्य यजमानस्य गोत्रोपवस्य परिपाल गोत्रोपवस्य चिरुमामिल नरसिंहमूर्ति नामधेयस्य यजमानस्य गोत्रोपवस्य परिपाल गोत्रोपवस्य वेलगा सत्यनारायण मूर्ति नामधेयस्य धर्मवती समेतस्य अनुराधा नामधेयस्य मंगलायरम नामधेयस्य यजमानस्य उप्पु कृष्णप्रसाद नामधेयस्य धर्मवती समेतस्य विजयलक्ष्मी नामधेयस्य यजमानस्य वेंकटेश्वर नामधेयस्य धर्मवती समेतस्य पद्मावती नामधेयस्य यजमानस्य गोत्रोपवस्य कामराजो प्रमीला नामधेयस्य काशीपति गोत्रोपवस्य कामराज प्रमीला नामधेयस्य यजमानस्य गोत्रोपवस्य चतुराबल गोत्रोपवस्य नेरल वेंकट हरिप्रसाद नामधेयस्य धर्मवती समेतस्य वाणी नामधेयस्य यजमानस्य गोत्रोपवस्य ग्रंथशिल गोत्रोपवस्य बाबोनु तरुण कुमार नामधेयस्य धर्मवती समेतस्य मौनिका नामधेयस्य देवर्षमित्ता नामधेयस्य धन्वीश्वर नामधेयस्य लक्ष्मी कुमारी नामधेयस्य यजमानस्य गोत्रोपवस्य गंधशिल गोत्रोपवस्य नीलवाणी चिन्ना नामधेयस्य धर्मवती समेतस्य अरुणश्री नामधेयस्य यजमानस्य कुमारस्य जन्वंत मनोज नामधेयस्य अनुषा नामधेयस्य यजमानस्य गोत्रोपवस्य वेलिचट्ल गोत्रोपवस्य कनिगालकुल लक्ष्मी काशीनाथ नामधेयस्य कनिगालकुल काशीनाथ नामधेयस्य धर्मवती समेतस्य नलिनी देवी नामधेयस्य यजमानस्य कुमारस्य साई भरद्वाज नामधेयस्य प्रवलिका नामधेयस्य कार्तिक नामधेयस्य यजमानस्य गुंटूर प्रकाश नामधेयस्य प्रतिमा नामधेयस्य यजमानस्य चंद्रोद गोत्रोपवस्य अच्छमांबा नामधेयस्य यजमानस्य देशट्ल गोत्रोपवस्य वालिनेनि सुब्बाराव नामधेयस्य धर्मवती समेतस्य माधवीरथ नामधेयस्य वराहमिहर नामधेयस्य कुमारस्य श्रीवर्षिणी नामधेयस्य यजमानस्य गोत्रोपवस्य भारद्वाज गोत्रोपवस्य राजीव कुमार नामधेयस्य धर्मवती समेतस्य शांति नामधेयस्य यजमानस्य मौनकुल गोत्रोपवस्य कोल्लिकर श्रीकांत नामधेयस्य धर्मवती समेतस्य वेंकटवासवी नामधेयस्य यजमानस्य कुमारस्य नागश्रेष्ठ साई रोशन नामधेयस्य कुमारस्य साई सारिका नामधेयस्य यजमानस्य
సకుటుంబానాం క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మనోవాక్యామరసిద్ధ్యర్థం పుత్రపుత్రావృత్యర్థం వంశావృత్యర్థం శ్రీ శ్రీ ముక్తేశ్వర సహిత శ్రీ సీతారామచంద్ర స్వామి దేవత సంపూర్ణ అనుగ్రహ ఆశీర్వచన సిద్ధ్యర్థం సమస్త నవగ్రహ సప్మ కీడ పీడ దోష నివారణార్థం కాశీ కార్తీక మాసేన శ్రీ ముక్తేశ్వర స్వామి అభిషేకార్థం శ్రీ ముక్తేశ్వర స్వామి దేవత సంకల్ప పూజాంచ కరిష్యే. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం ఆప్యాయ ఆటగదరా శివా ఆటగద కేశవ ఆటగదరా శివా ఆటగద కేశవ ఆటగదరా నీకు అమ్మ తోడు ఆటగదరా శివా ఆటగద కేశవా ఆటగద జననాలు ఆటగద మరణాలు మధ్యలో ప్రణయాలు ఆట నీకు ఆటగద సొంతాలు ఆటగద పంతాలు ఆటగద సొంతాలు ఆటగద పంతాలు ఆటగద అంతాలు ఆట నీకు ఆటగదరా శివా ఆటగద కేశవా ఆటగదరా శివా ఆటగద కేశవ ఆటగదరా నీకు అమ్మ తోడు ఆటగదరా శివా ఆటగద కేశవా ఆటగదరా నలుపు ఆటగదరా తెలుపు నలుపు తెలుపుల గెలుపు ఆట నీకు ఆటగదరా మన్ను ఆటగదరా మిన్ను ఆటగదరా మన్ను ఆటగదరా మిన్ను మిథ్యలో ఉంచి ఆడేవు నన్ను ఆటగదరా శివా ఆటగద కేశవా ఆటగదరా శివా ఆటగద కేశవ ఆటగదరా నీకు అమ్మ తోడు ఆటగదరా శివా ఆటగద కేశవా ఆటగదరా శివా ఆటగద కేశవా नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय सर्वेश्वराय सदाशिवाय सर्वेश्वराय सदाशिवाय महादेवाय नमः महादेवाय नमः महादेवाय नमः योगेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय
शिवतराय च शिवतराय च ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उदोदहिषवे नमः नमस्ते अस्तु धर्मदेवाहुभ्यामुदते नमः या तैषु शिवतमा शिवं भगवते नमः शिवात्मव्याय तमदयानो रुद्रमय या ते रुद्रशिवा तनोन घोरापामगासिनि तया नस्तन्वा सप्तमया गिरिसप्ताभिचाकसीः या विशुद्गिरिसप्तहस्तेभिवस्यस्तवे शिवान् गिरिस्ततां कुरुमाहि पुंसि पुरुषं जगत् शिवेन वचसा त्वा गिरिसाख्या वदामसि यदा नस्तममित्यगदयश्वगुं सुमना असद अद्योचरिति वक्ता प्रथमो दैव्योऽभिषक् अहेगच्च सर्वाञ्जम्बयन् सर्वाच्चयातुधान्यः कसव्यस्ताम्रो अरुणौ तव प्रस्तमङ्गलः हे चेमागुं रुद्रा अवितो रिक्षस्सुदा सहस्रशो वैशाखं हेर ईमहे असव्यो वसद्पतिनीलग्रीवो विलोहितः उदैनं गोपालसन्नतसन्नतार्यः उदैनं विस्माभूतानि सदुष्टामृतयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अनोयस्य सत्त्वामोहं तेभ्यो करं नमः प्रमुञ्च धर्मनस्ममुभयोरात्मयोज्ञां याञ्चदेष्टव अयाञ्चदे हस्त इषवत्पराता भगवोपा नवदत्य धनुष्पकं सहस्राक्षतदेशुले निषेर्य संज्ञानां मुखा शिवोनस्सुमना भव विद्यं धनुत्तपद्भिनो विसर्योपानवागुं उत अनेशन्नस्य शव आभुरस्य निषङ्गदेः या देहे दीर्घेरुष्टमहस्ते बभूवते तनुः या देहे दीर्घेरुष्टमहस्ते बभूवते तनुः तयास्मान् विश्वदस्ममेष्मया परिभुज नमस्ते अस्मा